गुरुगीता द्वितीयोऽध्यायः। अथ द्वितीयोऽध्यायः। ध्यानं शृणु महादेवी सर्वानन्दप्रदायकं सर्वसौख्यकरं चैव भुक्तिमुक्तिप्रदायकम्। श्रीमत्परं ब्रह्मगुरुं स्मरामि, श्रीमत्परं ब्रह्मगुरुं भजामि, श्रीमत्परं ब्रह्मगुरुं वदामि, श्रीमत्परं ब्रह्मगुरुं नमामि। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं नमामि। हृदम्बुजे करिकन्निकमज्ज संस्थे सिंहासने संस्थित दिव्यमूर्तिं ध्यायेत् गुरुं चन्द्रकलाप्रकाशं सच्चित्सुखाभीष्टवरं ददानं श्वेताम्बरं श्वेतविलेपपुष्पं मुक्ताविभूषं मुदितं द्विनेत्रं वामाङ्कपेतस्थितदिव्यशक्तिं मन्दस्मितं पूर्णकृपानिधानम् आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजभावयुक्तं योगीन्द्रमीड्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं नमामि। वन्दे गुरूणां चरणारविन्दं सन्दर्शितस्वात्मसुखावबोधे जनस्य ये जाङ्गलिकायमाने संसारहालाहलमोहशान्त्यै अस्मिन् सृष्टिस्थितिध्वंस निग्रहानुग्रहात्मकं कृत्यं पञ्चविधं शश्वत् वासते तं गुरुं भजे। पादाब्जे सर्वसंसारदावकालानलं स्वके ब्रह्मरन्ध्रे स्थिताम्बोजमध्यस्थं चन्द्रमण्डलम् अखधादित्रि रेखाब्जे सहस्रदलमण्डले हंसपार्श्वत्रिकोणे च स्मरेत्तन्मध्यगं गुरुं नित्यं शुद्धं निराभासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं गुरुं ब्रह्मा नमाम्यहम्। सकलभुवनसृष्टिः कल्पिता शेषसृष्टिः निखिलनिगमदृष्टिः तत्पदार्थैकसृष्टिः अतद्गण परमेष्टिः तत्पदार्थैकदृष्टिः भवगुणपरमेष्टिर्मोक्षमार्गैकदृष्टिः सकलभुवनरङ्गस्थापनास्तम्भयष्टिः सकरुणरसवृष्टिसत्त्वमाला समष्टिः सकलसमयसृष्टि सच्चिदानन्ददृष्टिः निवसतु मयि नित्यं श्रीगुरो दिव्यदृष्टिः। न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं शिवशासनतः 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 न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं शिवशासनतः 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 शिवशासनतः। इदमेव शिवम् इदमेव शिवम् इदमेव शिवम् इदमेव शिवम् हरिशासनतो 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 हरिशासनतः। विदितं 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 विजनं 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 विदिशासनतो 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 विदिशासनतः। एवं विदं गुरुं ज्ञात्वा ज्ञानमुत्पद्यते स्वयं तथा गुरूपदेशेन मुक्तोऽहमिति भावयेत्। गुरूपदिष्टमार्गेण मनःशुद्धिं तु कारयेत्
अनित्यं खण्डयेत् सर्वं यन्ति यत्किञ्चिदात्मगोचरं ज्ञेयं सर्वं प्रतीतं च ज्ञानं च मन उच्यते ज्ञानं ज्ञेयं समं कुर्यात् नान्यः पन्थात् द्वितीयकः किमत्र बहुनोक्तेन शास्त्रकोटिशतैरपि दुर्लभा चित्तविश्रान्तिः विना गुरुकृपां पराम् करुणा खड्गपातेन चित्वा प्राशास्त्रकं शिशोः सम्यगानन्दजनकः सद्गुरुस्सोऽभिधीयते एवं श्रुत्वा महादेवी गुरुनिन्दां करोति यः स याति नरकान् घोरान् यावच्चन्द्रदिवाकरो यावत्कलान्तको देहस्तावद्देवि गुरुं स्मरेत् गुरुलोपो न कर्तव्यः स्वच्छन्दो यदि वा भवेत् हुङ्कारेण न वक्तव्यं प्राज्ञशिष्यै कदाचन गुरोरग्र न वक्तव्यम् असत्यं तु कदाचन गुरुं त्वं कृत्य हुं कृत्य गुरुसान्निध्यभाषणः अरण्ये निर्जले देशे सम्भवेत् ब्रह्मराक्षसः अद्वैतं भावयेन् नित्यं सर्वावस्थासु सर्वदा कदाचिदपि नो कुर्यात् अद्वैतं गुरुसन्निधौ दृश्यविस्मृतिपर्यन्तं कुर्यात् गुरुपदार्चनं तादृशस्यैव कैवल्यं न च तद्वतिरेकिणः अपि सम्पूर्णतत्त्वज्ञो गुरुत्यागी भवेद्यदा भवत्येव हि तस्यान्तकाले विक्षेपमुत्कटम् गुरुकार्यं न लङ्घेत न पृष्ट्वा कार्यमाचरेत् न ह्युत्तिष्ठेद्दिशेन त्वा गुरुसद्भावशोभितः गुरौ सति स्वयं देवी परेषां तु कदाचन उपदेशं न वै कुर्यात् तदा चेत् राक्षसो भवेत् न गुरोराश्रमे कुर्यात् दुष्पानं परिसर्पणं दीक्षाव्याख्या प्रभुत्वादि गुरोराज्ञां न कारयेत् नोपाश्रयं च पर्यङ्कं न च पादप्रसारणं नाङ्गभोगादिकं कुर्यात् न लीलामपरामपि गुरूणां सदसद्वापि यदुक्तं तन्न लङ्घयेत् कुर्वन्नाज्ञां दिवारात्रौ दासवं निवसेत् गुरो अदत्तं न गुरो द्रव्यम् उपभुञ्जीत् कर्हिचित् दत्ते च रङ्कवक्त्राढ्यं प्राणोप्येतेन लभ्यते पादुकासनशय्यारी गुरुणा यदभीष्टितं नमस्कुर्वीत तत्सर्वं पादाभ्यां न स्पृशेत् क्वचित् गच्छतः पृष्ठतो गच्छेत् गुरुच्छायां न लङ्घयेत् नोल्बणं धारयेत् द्वेषं नालङ्कारां ततोल्बणान् गुरुनिन्दाकरं दृष्ट्वा धावयेदधवासयेत् स्थानं वा तत्परित्याज्यं जिह्वाच्छेदाक्षमो यदि नोच्चिष्टं कस्यचिद्धेयं गुरोराज्ञां न च त्यजेत् कृत्समुच्चिष्टमादाय हविरिव भक्षयेत् स्वयं नानृतं नाप्रियं चैव न गर्वं नापि वा बहु न नियोगपरं ब्रूयात् गुरोराज्ञां विभावयेत् प्रभो देवकुलेशानां स्वामिन् राजन् कुलेश्वर इति सम्बोधनैर्भीतो गुरुभावेन सर्वदा मुनिभिः पन्नगैर्वापि सुरैर्वा शापितो यदि कालमृत्युभयाद्वापि गुरुसन्त्राति पार्वती अशक्ता हि सुराज्याच्छा यशक्त्या मुनयस्तदा गुरुशापोपपन्नस्य रक्षणाय च कुत्रचित् मन्त्रराजमिदं देवी गुरुरित्यक्षरद्वयं स्मृतिवेदपुराणानां सारमेव न संशयः सत्कारपूमानपूजार्थं
दण्डकाशयवधारणः सन्न्यासी न वक्तव्यः सन्न्यासी ज्ञानतत्परः विजानन्ति महावाक्यं गुरोश्चरणसेवया ते वै सन्न्यासिनः प्रोक्ता इतरे वेषधारिणः नित्यं ब्रह्मा निराकारं निर्गुणं बोधयेत् परं भासयन् ब्रह्मभावं च दीपो दीपान्तरं यथा नित्यं ब्रह्मा निराकारं निर्गुणं सत्यचिद्धनं यः साक्षात् कुरुते लोके गुरुत्वं तस्य शोभते गुरुप्रसादतः स्वात्मन्यात्मा रामनिरीक्षणात् समता मुक्तिमार्गेण स्वात्मज्ञानं प्रवर्तते आब्रह्मस्तम्भपर्यन्तं परमात्मस्वरूपकं स्थावरं जङ्गमं चैव प्रणमामि जगन्मयं वन्देऽहं सच्चिदानन्दं भावातीतं जगद्गुरुं नित्यं पूर्णं निराकारं निर्गुणं स्वात्मसंस्थितं परात्परतरं ध्याये नित्यमानन्दकारकं हृदयाकाशमध्यस्थं शुद्धस्फटिकसन्निभं स्फाटिके स्फाटिकं रूपं दर्पणे दर्पणो यथा तदात्मनि चिदाकारमानन्दं सोऽहमित्युता अङ्गुष्ठमात्रं पुरुषं ध्यायेच्छ चिन्मयं हृदि तत्र स्फुरति यो भावः शृणु तत्कथयामि ते अदोहममरोहं च अनादिनिधनोह्ययं यहम् अविकारश्चिदानन्दो ठनीयान् महतो महान् अपूर्वमपरं नित्यं स्वयं ज्योतिर्निरामयं विरजं परमाकाशं ध्रुवमानन्दमव्ययम् अगोचरं तथागम्यं नामरूपविवर्जितं निःशब्दं तु विजानीयात् स्वभावात् ब्रह्म पार्वती यथा गन्धस्वभावत्वं कर्पूरकुसुमादिषु शीतोष्णत्वस्वभावत्वं तथा ब्रह्मणि शाश्वतं यथा निजस्वभावेन कुण्डले घटकादयः सुवर्णत्वेन तिष्ठन्ति तदाहं ब्रह्म शाश्वतं स्वयं तदा विधो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटो भृङ्ग इव ध्यानाध्यता भवति तादृशः गुरुध्यानं तदा कृत्वा स्वयं ब्रह्ममयो भवेत् पिण्डे पदे तथा रूपे मुक्तास्ते नात्र संशयः श्रीपार्वती उवाच पिण्डं किं तु महादेव पदं किं समुदाहृतं रूपातीतं च रूपं किं एतदाख्याहि शङ्कर श्रीमहादेव उवाच पिण्डं कुण्डली शक्तिः पदं हंसमुदाहृतं रूपं बिन्दुरिति ज्ञेयं रूपातीतं निरञ्जनं पिण्डे मुक्ता पदे मुक्ता रूपे मुक्ता वरानने रूपातीते तु ये मुक्तास्ते मुक्ता नात्र संशयः गुरुर्ध्यानेनैव नित्यं देही ब्रह्ममयो भवेत् स्थितस्य यत्र कुत्रापि मुक्तोऽसौ नात्र संशयः ज्ञानं वैराग्यमैश्वर्यं यशस्वी स्वमुदाहृतं षड्गुणैश्वर्ययुक्तो हि भगवान् श्रीगुरुप्रिये गुरुशिवो गुरुर्देवो गुरुर्बन्धुः शरीरिणां गुरुरात्मा गुरुर्जीवो गुरोरन्यन्न विद्यते एकाकी निःस्पृहः शान्तश्चिन्ता चिन्तासूयादिवर्जितः बाल्यभावेन यो भाति ब्रह्मज्ञानी स उच्यते न सुखं वेदशास्त्रेषु न सुखं मन्त्रयन्त्रके गुरो प्रसादादन्यत्र सुखं नास्ति महीतले चार्वाकवैष्णवमते सुखं प्राभाकरेण हि गुरोपादान्तिके यद्वत् सुखं वेदान्तसम्मतं न तत्सुखं सुरेन्द्रस्य न सुखं चक्रवर्तिनां यत्सुखं वीतरागस्य मुनिरेकान्तवासिनः नित्यं ब्रह्मरसं पीत्वा तृप्तो यः परमात्मनि चन्द्रं च मन्यते तुच्छं नृपाणां तत्र का कथा यतः परमकैवल्यं गुरुमार्गेण वै भवेत् गुरुभक्तिरतः कार्या सर्वदा मोक्षकाङ्क्षिभिः एक एवाद्वितीयोऽहं गुरुवाक्येन निश्चितः
ఏవమభ్యస్యతా నిత్యం న సేవ్యం వైవనాంతరం అభ్యాసాన్ నిమిషేనైవ సమాధిమధిగచ్చతి ఆజన్మజనితం పాపం తక్షణాదేవ నశ్యతి కిమావాహనమవ్యక్తే వ్యాపకే కిం విసర్జనం అమూర్తే చ కథం పూజా కథం ధ్యాన నిరామయే గురుర్విష్ణు సత్వమయో రాజసశ్చతురాననః తామసో రుద్రరూపేణ సృజత్యవతి హంతి చ స్వయం బ్రహ్మమయో భూత్వా తత్పరం చావలోకయేత్ పరాత్ పరతరం నాన్యత్ సర్వగం తన్నిరామయం తస్యావలోకనం ప్రాప్య సర్వసంగ వివర్జితః ఏకాకీ నిస్పృహः శాంతః స్థాతవ్యం తత్ప్రసాదతః లబ్ధం వా ధనలబ్ధం వా స్వల్పం వా బహుళం తథా నిష్కామేనైవ భోక్తవ్యం సదా సంతుష్టమానసః సర్వజ్ఞపదమిత్యాహుర్దేహి సర్వమయో భువి తదానందః సదా శాంతో రమతే యత్ర కుత్రచిత్ యత్రైవ తిష్టతే సోపి సదేశః పుణ్యభాజనః ముక్తస్య లక్షణం దేవి తదాగ్రే ఖదితం మయా ఉపదేశస్వయం దేవి గురుమార్గేణ ముక్తిదః గురుభక్తి తదాత్యంత కర్తవ్యా వై మనీషిభిః నిత్యయుక్తాశ్రయः సర్వవేదకృత్ స్వపరజ్ఞానదాతా చ తం వందే గురుమీశ్వరం యద్యప్యదీతా నిగమాః షడంగా ఆగమాః ప్రియే అధ్యాత్మాదీని సహస్రాణి జ్ఞానం నాస్తి గురుం వినా శివపూజారతో వాపి విష్ణుపూజారతోధవా గురుతత్వవిహీనశ్చేత్ తత్సర్వం వ్యర్థమేవ హి శివస్వరూపమజ్ఞాత్వా శివపూజా కృతా యది సా పూజా నామమాత్రం స్యాత్ చిత్రదీపైవ ప్రియే సర్వం స్యాత్ సఫలం కర్మ గురుదీక్షా ప్రభావతః గురులాభ సర్వలాభో గురుహీనస్తు బాలిశః గురుహీన పశుకీట పంతగు వక్తుమర్హతి శివరూపం స్వరూపం చ న జానాతి యతః స్వయం తస్మాత్ సర్వప్రయత్నేన సర్వసంగ వివర్జితః విహాయ శాస్త్రజాలాని గురుమేవ సమాశ్రయేత్ నిరస్తః సర్వసందేహో ఏకీకృత్య సుదర్శనం రహస్యం యో దర్శయతి భజామి గురుమీశ్వరం జ్ఞానహీనో గురుస్త్యాజ్యో విద్యావాదీ విడంబకః స్వవిశ్రాంతి న జానాతి పరశాంతిం కరోతి కిం శిలాయాః కిం పరం జ్ఞానం శిలాసంగ ప్రతారణే స్వయం తత్తుం న జానాతి పరం నిస్తారయేత్ కథం న వందనీయాస్తే కష్టం దర్శనాత్ భ్రాంతికారకాః వర్జయేతాం గురూన్ దూరే ధీరస్య తు సమాశ్రయేత్ పాషండిన పాపరత నాస్తికా భేదబుద్ధయః ఈలంబట దురాచార కృతఘ్న భకవృత్తయః కర్మభ్రష్ట క్షమానస్థ నింద్యత కైశ్చవారిణః కామిన క్రోధినశ్చైవ హింస్రాశ్చండా శఠాస్తదా జ్ఞానలుప్తా న కర్తవ్యా మహాపాపాస్తదా ప్రియే ఏభ్యో భిన్నో గురుశ్రేషేభ్యః ఏకవర్గ్యా విచార్య చ శిష్యాదన్యత్ర దేవేశి నవదేద్యస్య కస్యచిత్ నరాణాం చ ఫలప్రాప్తౌ భక్తిరేవ హి కారణం గూఢో దృఢశ్చ క్రీతశ్చ మౌనేన సుసమాహితః సకృత్కామగతో వాపి పంచదా గురురీరితః సర్వం గురుముఖాల్లబ్ధం సఫలం పాపనాశనం యజ్ఞదాత్మహితం వస్తు తత్తద్రవ్యం న వంచయేత్ గురుదేవార్పణం వస్తు తేన తుష్టోస్మి సువ్రతే శ్రీగురో పాదుకాం ముద్రాం మూలమంత్రం చ గోపయేత్ నతాస్మి తేనాదపదారవిందం బుద్ధీంద్రియ ప్రాణమనోవతోభిః యచ్చింత్యతే భావిత ఆత్మయుక్తౌ
मुमुक्षुभिः कर्ममयोपशान्तये अनेन यद्भवेत् कार्यं तद्वदामि तव प्रिये लोकोपकारकं देवि लौकिकं तु विवर्जयेत् लौकिकधर्मतो याति ज्ञानहीनो भवान्नवे ज्ञानभावे च यत्सर्वं कर्मनिष्कर्मशाम्यति इमां तु भक्तिभावेन पठेद्वै शृणुयादपि लिखित्वा यत्प्रदानेन तत्सर्वं फलमश्नुते गुरुगीतामिमां देवी हृदि नित्यं विभावय महाव्याधिगतैः दुःखैः सर्वदा प्रजपेन्मुदा गुरुगीताक्षरैकैकं मन्त्रराजमिदं प्रिये अन्ये च विविधां मन्त्रकलां नार्हन्ति षोडशीम् अनन्तफलमाप्नोति गुरुगीता जपेन तु सर्वपापहरा देवी सर्वदारिद्र्यनाशिनी अकालमृत्युहरा चैव सर्वसङ्कटनाशिनी यक्षराक्षसभूतादितोरव्याघ्रविघातिनी सर्वोपद्रवकुष्ठादि दुष्टदोषनिवारिणी यत्फलं गुरुसान्निध्य तत्फलं पठनात् भवेत् महाव्याधिहरा सर्वभुविभूते सिद्धिदा भवेत् अथवा मोहने वश्ये स्वयमेव जपेत् सदा कुशदूर्वासने देवी ह्यासने शुभ्रकम्बले उपविश्य ततो देवी जपेदेकाग्रमानसः शुक्लं सर्वत्र वै प्रोक्तं वश्ये रक्तासनं प्रिये पद्मासने जपे नित्यं शान्तिवश्यकरं परं वस्त्रासने च दारिद्र्यं पाषाणे रोगसम्भवः मेदिन्यां दुःखमाप्नोति काष्ठे भवति निष्फलं कृष्णाजिने ज्ञानसिद्धिः मोक्षश्रेयव्याघ्रचर्मणि कुशासने ज्ञानसिद्धिः सर्वसिद्धिस्तु कम्बले आग्नेयां कर्षणं चैव वायव्यां शत्रुनाशनं नैऋत्यां दर्शनं चैव ईशान्यां ज्ञानमेव च उदङ्मुखशान्तिरूप्याप्ये वश्ये पूर्वमुखस्तदा याम्ये तु मारणं प्रोक्तं पश्चिमे च धनागमः मोहनं सर्वभूतानां बन्धमोक्षकरं परं देवराजप्रियकरं राजानं वशिमानयेत् मुखस्तम्भकरं चैव गुणानां च विवर्धनं दुष्कर्मनाशनं चैव तथा सत्कर्मसिद्धिदम् असिद्धं साधयेत् कार्यं नवग्रहभयापहं दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकं मोक्षशान्तिकरं चैव बन्धमोक्षकरं परं स्वरूपज्ञाननिलयं गीताशास्त्रमिदं शिवे यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चयं नित्यं सौभाग्यदं पुण्यं तापत्रयकुलापहं सर्वशान्तिकरं नित्यं तदा वन्ध्या सुपुत्रदम् अवैधव्यकरं श्रीणां सौभाग्यस्य विवर्धनम् आयुरारोग्यमैश्वर्यं पुत्रपौत्रविवर्धनं निष्कामजापि विधवा पटेन्मोक्षमवाप्नुयात् अवैधव्यं सकामातु लभते चान्यजन्मनि सर्वदुःखमयं विघ्नं नाशयेत्तापहारकं सर्वपापप्रशमनं धर्मकामार्थमोक्षदं यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं काम्यानां कामधेनुर्वै कल्पते कल्पपादपः चिन्तामणिश्चिन्तितस्य सर्वमङ्गलकारकं लिखित्वा पूजयेद्यस्तु मोक्षश्रियमवाप्नुयात् गुरुभक्तिर्विशेषेण जायते हृदि सर्वदा जपन्ति शाक्ता सर्वाश्च गाणपत्याश्च वैष्णवाः शैवाः पाशुपताः सर्वे सत्यं सत्यं न संशयः इति श्रीस्कन्दपुराणे उत्तरखण्डे उमामहेश्वरसंवादे श्रीगुरुगीतायां द्वितीयोऽध्यायः समाप्तः।